ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। सर्वेषां महाजनानां गतं हृतं नष्टं च लभ्यर्थं कार्तवीर्यार्जुन जपम् अद्य करिष्ये। ध्यानम्। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्, तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यः कलद्वेषी कार्तवीर्यः सुतो बली, सहस्रबाहुः शत्रुघ्नो रक्तवासादनुर्धरः। रक्तगन्धो रक्तमाल्यो राजा स्मर्तुरभीष्टदः। 12 नामानि कार्तवीर्यस्य यः पठेत्, सम्पदस्तत्र जायन्ते जनस्तत्र वशं गतः। आनयत्यासु दूरस्थं क्षेमलाभयुतं प्रियम्। सहस्रबाहुं महितं शशरं शशापं, रक्ताम्बरं विविधरक्तकिरीटभूषम्। चोरादिदुष्टभयनाशनम् इष्टदं तं, ध्यायेन्महाबलविजृम्भितकार्तवीर्यम्। यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्, यन्नामानि महावीर्याश्चर्जुनः कार्तवीर्यवान्। हैहयाधिपते स्तोत्रं सहस्रावृत्तिकारितम्, वाञ्छितार्थप्रदं नृणां स्वराज्यं सुकृतं यदि। इति श्रीकार्तवीर्यार्जुन 12 नामस्तोत्रम् सम्पूर्णम्। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्, तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्, तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्, तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्, तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्, तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्, तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्, तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्, तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्, तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्, तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्, तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते।
कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते।